नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम्